अन्तिमसूत्राणाम् एकवारं पठनं कुर्मः। तर्हि तेन विसर्गसन्धिविषयस्य समाप्तिः भवति। सूत्राणि कानि इति द्रक्ष्यामः चेत् तत्र एकनिमिषं स्क्रीन् अपि शेर् करोमि। विसर्गसन्धिः विसर्गसन्धि न तु सन्धिः विसर्गसन्धि। स्क्रीन् दृश्यते वा न दृश्यते? न दृश्यते। Safari settings for this website. इदानीं दृश्यते वा? अस्तु महोदय। दृश्यते? आम् आम् महोदय। उत्तमम् उत्तमम्। तर्हि अत्र एकनिमिषं विसर्गसन्धिः। अत्र अन्तिमसूत्राणि सन्ति। प्रथमं सूत्रमस्ति एतत्तदोः सुलोपो कोरणैः समासे हलि। एतत्तदोः सुलोपो कोरणैः समासे हलि। तर्हि वदतु सर्वे एकवारम्। आरम्भं करोतु। प्रारम्भम् एकैकेन वक्तव्यं। शैलजा आरम्भं करोतु। न दृश्यते? अस्तु। न दृश्यते। एतत्तदोः सुलोपो कोरणं समासे हलि। कोरणैः समासे हलि। नै कोरणैः समासे हलि। एतत्तदोः सुलोपो कोरणैः समासे हलि। उत्तमं। युवि महोदय? न दृश्यते महोदय। न दृश्यते वा? दृश्यते महोदय। दृश्यते महोदय। दृश्यते न। तर्हि उपरि एतत्तदोः सुलोपो कोरणं समासे हलि। उत्तमं। जेके महोदय? एतत्तदोः सुलोपो कोरणैः समासे हलि। सुलोपो सुलोपो कोरणैः समासे हलि। विद्या महोदय? एतत्तदोः सुलोपो कोरणैः समासे हलि। गुरुराज महोदय? एतत्तदोः सुलोपो कोरणैः समासे हलि। अस्तु। स्मिता महोदय? एतत्तदोः सुलोपो कोरणैः समासे हलि। उत्तमं। कः वशिष्ठ? शैलजा महोदय अपि अस्ति वा? न दृश्यते महोदय। भवती अस्ति खलु अत्र? इदानीं पठतु कृपया। एतत्तदोः सुलोपो कोरणैः समासे हलि। उत्तमम्। अन्यः कोऽपि अस्ति वा अत्र? तावदेव खलु? अस्तु उत्तमं। तर्हि अनुवृत्तिसहितसूत्रं किम् अस्ति? एतत्तदोः सुलोपः। सुलोपो इत्यस्य स्थाने सुलोपः इति तु वयं जानीमः। अत्र अ इति अस्ति इत्यस्मात् कारणात् अवग्रहचिह्नः। तर्हि अकोरनै समासे तस्य किम्? अकोः विसर्गस्य स्थाने अत्रापि रेफः आगतः। तर्हि तस्य स्थाने अ इति चिन्तयतु। तर्हि किं भवति? एतत्तदोः सुलोपः
अकोः अनै समासे हलि इति पदच्छेदः कर्तुं शक्नुमः। स्पष्टं? तस्य विषये कोऽपि प्रश्नः? एतत् तदोः इति प्रथमं पदं, सुलोपः अकोः अनै समासे हलि, तर्हि हलि इति अन्ते अस्ति सूत्रे साक्षात्। तं पदं तत्पदम् अहं पूर्वं स्थापितवान्, तत्र न कोऽपि क्लेशः। संहितायाम् इत्यस्य अधिकारः, तर्हि आहत्य किं भवति? एतत् तदोः सुलोपः हलि संहितायाम् अकोः अनै समासे, एतानि पदानि। तर्हि अत्र प्रत्येकस्य पदस्य का विभक्तिः, कः वा अर्थः इति द्रक्ष्यामः। एतत् तदोः किं भवति अत्र? चिन्तयतु एकवारम् अपि ऊहां करोतु, कः वा अर्थः भवेत् एतस्य? एतत् अधः तस्य स्थाने। अधः इति भवितुम् अर्हति वा? एतत् तदः किं? तत् तत्, उत्तमम्। एतत् तत् द्वयोः। उत्तमम्। एतत् तत्, तर्हि पदस्य अन्ते तत् अस्ति इत्यस्मात् कारणात् यदि अहं स्थापयामि, एतत् इति चिन्तयतु, तत् इति चिन्तयतु। आहत्य किं भवति? एतत् तत्, एतदपि स्पष्टं? तर्हि अत्र द्वयोः मेलने किं भवति? षष्ठी द्विवचनम् एतत् तदोः। न, प्रथमाविभक्त्यां कथं वदामः? एतत् तदौ भवति वा? नपुंसकलिङ्गपदं खलु? ओ एतत् तत् तदी, एतत् तदी, तदे। तदे। अन्तिमस्य तकारस्य एतत् तते इति चिन्तयतु। एतत् तद् इति रूपम्, एतत् तदे, तयोः षष्ठीविभक्तिरूपम्। तर्हि एतत् तत् द्वयोः इति चिन्तयतु मनसि। एतत् तदोः इत्यनेन किं सूचितमस्ति? एतत् तथैव तत्, एतयोः पदयोः द्वयोः किमपि भवति। स्पष्टं? तर्हि सूत्रे किं भवति? एतत् तदोः इत्युक्ते एतत् अस्ति, तत् अस्ति, द्वयोः पदयोः षष्ठी। षष्ठी किं सूचयति? स्थाने। तर्हि एतयोः स्थाने किं भवति? सुलोपः। सुलोपः इति प्रथमाविभक्त्यन्तं पदम्। एतेन किं सूचितं? सु इत्यस्य लोपः। सु इति प्रत्ययः आगच्छति चेत् तस्य प्रत्ययस्य लोपः। सु इति प्रत्ययः कदा आगच्छति? सुप्रत्ययेषु प्रथमम् एव प्रत्ययः अस्ति सु इति। सु साक्षात् सु इति अस्ति। तर्हि प्रथमा विभक्ति एकवचननिमित्तम् एषः प्रत्ययः सु इति, तस्य लोपः। एतत् तदोः सुलोपः भवति इति पञ्चमी अपि भवति, क्षम्यताम्, एतत् तदोः इति षष्ठी अपि भवितुम् अर्हति, पञ्चमी अपि भवितुम् अर्हति। यत्र का वा विभक्ति इति द्रक्ष्यामः एकवारम् अष्टाध्याय्यामपि। सु इति उपदेशे जनुनासिक इत् न वा? भवति खलु, तावदेव। तद् भूत्वा एव सकार एव अवशिष्यते। परन्तु अत्र सुलोपः इति अस्ति। इत्युक्ते यः सकारः सु इत्यस्मात् कारणात् आगतः तस्यैव लोपः, न तु अन्यस्य कस्यापि सकारस्य। सु इत्यस्मात् प्रत्ययात् यः सकारः आगच्छति तस्य लोपः। यथा पूर्वमपि अस्माभिः दृष्टमस्ति खलु, रु इत्यस्मात् आगतः रकारः अस्ति चेत् तस्य एव लोपः। किमपि कार्यम् अत्रैव अस्ति। रोः उत् इत्युक्ते रु इत्यस्मात् यः रकारः आगच्छति तस्य किमपि कार्यं, तावदेव अत्रापि। परन्तु अत्र अनुनासिकत्वम् अस्ति, तत्र ओः साक्षात् अस्ति, सूत्रे दत्तं नास्ति। अत्र सूत्रे अनुनासिकत्वं मया न दृष्टं, भवति वा न इति।
परन्तु प्रायः सूत्रे अनुनासिकत्वं नास्ति अत्र। तर्हि एतस्य अर्थः किं? सु इति प्रत्ययात् यः सकारः आगच्छति तस्य लोपः इति प्रथमाविभक्तिपदस्य अर्थः अत्र। तर्हि कदा वा भवति एतादृशं कार्यं? हलि परं हल् प्रत्याहारस्य कश्चन वर्णः अस्ति चेत् संहितायाम् अवसरे इत्यपि वयं जानीमः। इत्यस्य कार्यस्य अपवादाः अपि सन्ति। कार्यं किं विहितमस्ति एतेन सूत्रेण? एतत् तत् एतयोः पदयोः अनन्तरं यः सकारः आगच्छति सु इत्यस्मात् कारणात् तस्य लोपः इति पञ्चमी विभक्ति, न तु तस्मात् स्थाने पञ्चमी विभक्ति परकार्यं सूचयति। कदा भवति? हलि परे संहितायाम् अवसरे तस्य अपवादाः सन्ति अकोः अनयसमासे इति तदपि द्रक्ष्यामः। तर्हि एकवारम् अष्टाध्याय्यां किं दत्तमस्ति द्रक्ष्यामः। अष्टाध्यायी.com इति तत्र पश्यन्तु एकवारम्। अत्र गच्छामि, प्रायः अत्र भवेत् कुत्रापि। इत्यस्य आवश्यकता नास्ति। एतद् सुलोपो कोरणे समासे। अत्र एतत्तदोः षष्ठी द्विवचनं, षष्ठी इत्येव दत्तमस्ति, न तु पञ्चमी। एकवारं स्पष्टीकरणं कुर्मः तस्य। सुलोपः प्रथमा एकवचनम्, अकोः षष्ठी द्विवचनम्, अनै समासे सप्तमी एकवचनं, हलि सप्तमी एकवचनम्। तर्हि अत्र प्रथमं प्रामुख्येन अर्थः किमस्ति? अत्र एतत् तद् शब्दात् परस्य सुप्रत्ययस्य। तर्हि किमर्थमिति महोदयेन अत्र षष्ठी इति उक्तं न जाने। प्रायः अत्र पञ्चमी वक्तव्यम् इति मम चिन्तनम्। कार्यं किमस्ति इति अत्र पश्यन्तु एकवारं, तेन भवन्तः अपि चिन्तयितुं शक्नुवन्ति। उदाहरणार्थम् अत्र पश्यन्तु, अत्रैव उदाहरणं दत्तमस्ति। एतद् इति किमस्ति? एतद् शब्द प्रातिपदिकं वयं जानीमः वा? सर्वे जानन्ति? एतत् प्रातिपदिकस्य कानि रूपाणि अस्माभिः पूर्वं पठितानि? एतत् तत् न एतत् एषः एषः भवतु पुल्लिङ्गे, तथैव एषा भवतु स्त्रीलिङ्गे, नपुंसकलिङ्गे एतत्। एतद् एषः एषा प्रथमा विभक्ति एकवचनरूपाणि त्रिषु लिङ्गेषु। तेषां यानि रूपाणि सन्ति तेषां सर्वेषां मूलरूपं प्रातिपदिकम् इति किं वदामः? एतद्। एतत् एतत् तत्र अन्तिमस्य तकारस्य दकारः भवति सन्धिं भूत्वा, तस्य एतानि रूपाणि। तर्हि तस्य एतद् इत्यस्य अत्र पश्यामः एकवारम्। इत्यस्य आवश्यकता नास्ति, क्षम्यताम्। एषः इति चिन्तयतु। एषः विष्णुः इति किमपि अस्ति। एषः विष्णुः इत्येव वाक्यं चिन्तयतु। अत्र एषः इति पदं किमस्ति? एतत् विष्णुः। इत्यस्य पुल्लिङ्गे सु प्रत्ययः आगच्छति इति। एतत् सु इति मिलित्वा पुल्लिङ्गे एषः इति उदेति इति अस्माभिः पूर्वं न दृष्टं। सुप्रत्ययस्य कार्यं किम् अस्ति इति अस्माभिः न दृष्टं। तर्हि सु इति प्रत्ययः अस्ति, एतत् वयं जानीमः। यथा रामः इत्यत्र राम सु रामः इति भवति, तथैव सर्वनाम्नः अपि तावदेव प्रक्रिया। सर्वनामपदस्य सर्वनाम्नः अपि तावदेव प्रक्रिया। सर्वनामस्य यत् मूलरूपं प्रातिपदिकमस्ति तत्र सुप्रत्ययानां
योजनेन रूपाणि सिद्ध्यन्ति। यथा उदाहरणार्थम् एतत् इति रूपम् अस्ति, तत्र सु इति प्रत्ययः स्थापयामः, तस्मात् एषः इति पदम् उदेति। कथम्? अत्र किमपि कार्यं भवति इति अस्ति। किं कार्यम् इति अत्र दत्तमस्ति। उदाहरणार्थम् अत्र पश्यन्तु, एतद् इति आरम्भिकं रूपं, तत्र सु इति प्रत्ययः योजितः अत्र, विष्णुः इति किमपि अन्यत् पदम् अत्र। तर्हि अत्र आरम्भे किमपि प्रक्रिया भवति, तस्य विषये इदानीं चिन्ता मास्तु। तर्हि चिन्तनं किं भवतु, अत्र एष इत्येव चिन्तयतु। अत्र किमपि कार्यमस्ति, तस्य किम् इति इदानीमेव तस्य चिन्ता मास्तु। अन्ते अत्र कुत्रचित् सु इति प्रत्ययस्य योजना करणीया। तस्मिन् अवसरे एतेन सूत्रेण किं भवति, सु इत्यस्य प्रत्ययस्य लोपः भवति इत्येव अवगन्तव्यम्। सु इति प्रत्ययस्य कार्यं किं भवति, अस्माभिः यानि उदाहरणानि पूर्वं दृष्टानि, तत्र किं भवति, सु इत्यस्य सकारः अवशिष्यते। तस्य सकारस्य किं भवति, ससुजुषोः रोः इत्यस्मात् आरभ्य अन्यानि सूत्राणि आगत्य कार्यं कुर्वन्ति। सर्वे स्मरन्ति खलु? तर्हि अत्र आरम्भिकः यः सु प्रत्ययः, तस्य एव लोपः भवति यदि तस्मात् पूर्वम् एतद् अथवा तत् पदम् अस्ति चेत् इत्येव इत्यस्य आशयः। तेन किं भवति, अत्र आहत्य एषः इत्यस्मात् पूर्वं यः सकारः आगच्छेत् तस्य लोपः इत्येव। किमपि अन्यत् उदाहरणम् अस्ति चेत् किं भवति, यथा अस्माभिः दृष्टितं खलु, रामः गच्छति इति उदाहरणमस्ति चेत् विसर्गसन्धिः प्रक्रियायाम् अस्माकं प्रथमं सोपानं किं, रामस् इति चिन्तयित्वा विसर्गसन्धिनिमित्तं किं किं कार्यं भवति इति अस्माकं चिन्तनम्। एषः सकारः कुतः आगतः, एषः सकारः सुप्रत्ययात् आगतः। राम इति प्रातिपदिकम्, अनन्तरं सु प्रत्ययः अस्ति, तस्मात् एव एषः सकारः आगतः इति वयं जानीमः। तर्हि यदि रामपदम् अस्ति चेत् सु इत्यस्य उपदेशे जनुनासिक इत् इत्यनेन उकारस्य इत् संज्ञां भूत्वा लोपः भवति, सकारः एव अवशिष्यते, तस्मात् कारणात् रामस् गच्छति इति रूपम् उदेति इति अस्माभिः दृष्टमस्ति पूर्वमेव। यदि रामः इत्यस्य स्थाने एतद् अस्ति, एषः अस्ति इति चिन्तयतु, एषः गच्छति अस्ति चेत् अत्र किं भवति, एषः इत्यस्य मूलरूपं किम्, एतत्। अस्मिन् प्रसङ्गे सु इत्यस्य लोपः एव भवति, सः न आगच्छति। कस्यचित् कस्य अन्या कापि प्रक्रिया अस्ति यया एषः इति रूपं भवति एतद् इत्यस्य। कया प्रक्रियया एतद् इत्यस्य स्थाने एषः इति भिन्नः प्रश्नः, तस्य चिन्तनम् इदानीं मास्तु। किन्तु अस्माभिः किम् अवगन्तव्यम्, इदानीं सु प्रत्ययात् यः सकारः अत्र आगच्छेत् तस्य लोपः एव भवति। केन सूत्रेण, एतेन सूत्रेण। एतत्तदोः क्षम्यतां सुलोपः हलिपरे इत्येव सूत्रस्य आशयः। आशयः स्पष्टं वा? तदस्ति चेत् किं भवति, अत्र सः गच्छति इत्यस्य मूलरूपं किं, तत्। महोदय, कीबोर्ड एक्टिविटी न दृश्यते। किं न दृश्यते? When you type on the keyboard, it's not changing the screen. तर्हि अत्र सः गच्छति तद् गच्छति इति दृश्यते वा न दृश्यते? आमां द्रष्टुं शक्नोमि। Now it's visible. अस्तु अस्तु, हा। तर्हि तत् इति अस्ति, तत् इत्यस्मात् सु प्रत्ययः, एतादृशं वा लेखनम्? अस्तु अस्तु, प्रायः वेगेन लिखितवान्। अस्तु, तर्हि अत्र सु प्रत्ययस्य एव लोपः भवति। कस्मात् कारणात्, केन सूत्रेण? सु प्रत्ययात् पूर्वं तत् इति पदमस्ति। यदि एतद् भवतु नो चेत् तत् भवतु, एतयोः पदयोः परं यदि सु प्रत्ययः विहितः अस्ति चेत्
एतत् तदोः सुलोपः अकोः अनय समासे हलि इत्यनेन सूत्रेण सु इत्यस्य लोपः सुलोपः इत्येव इत्यस्य सूत्रस्य आशयः। स्पष्टम्? आम् महोदय, अन्येषां कोरन् कृते? कोरन् समासे किमर्थम्? तद्रक्ष्यामः। तर्हि आरम्भिक एतानि पदानि सन्ति, एतेषाम् अर्थः स्पष्टः वा? आम्। कः अन्नायि समासे तद् पश्यामः। इत्यस्य विषये कस्यचित् प्रश्नः नास्ति। अन्येषां स्पष्टं वा? तर्हि अत्र किमस्ति? अकः अनयसमासे इत्यस्य विषयः अस्ति चेत् अत्र किमस्ति? एतत् तदोः सुलोपः हलिसंहितायाम् अत्र अपवादाः सन्ति। यदि एषः एतद् अथवा तद् अक् अस्ति, अत्र अक् इत्यस्य विषयः अस्ति चेत् सुलोपः न भवति इति अपवादः। अक् इत्युक्ते किम्? अन्यत् एकं सूत्रमस्ति, तस्य इदानीमेव चर्चा मास्तु। अत्र उदाहरणं वदामि। उदाहरणं किम् इत्युक्ते, अत्र बालः इति पदमस्ति इति वयं जानीमः। बालकः अपि इति पदमस्ति। कः भेदः अत्र? अर्थभेदः अस्ति वा एतयोः पदयोः? नास्ति। नास्ति। आम् अस्ति इति चिन्तयामि। अस्माकं किं ज्ञानं? लघुबालकः किञ्चित् तथा नास्ति। नास्ति। बालः बालकः न कोऽपि भेदः तत्र। बालः वदतु अथवा बालकः वदतु, कोऽपि न भेदः। ककारस्य अभावः। सत्यम्। अत्र पदस्य आनुपूर्व्यां तु भेदः अस्ति एव, परन्तु एतयोः पदयोः समानता अस्ति अर्थस्य विषये। तयोः अर्थः समानः इति स्पष्टं। तथैव अत्र एतादृशानां रूपाणां प्रायः प्रयोगः न दृश्यते, किन्तु एषः इति पदम् अस्ति इति चिन्तयतु। तस्य एकं रूपम् अस्ति, एषकः इति। एषः भवतु एषकः भवतु, तत्र न कोऽपि भेदः। तथैव सः अस्तु अथवा सकः अस्तु, तत्र न कोऽपि भेदः। एतादृशानां पदानां प्रयोगः प्रायः न दृश्यते, किन्तु भाषायाम् एते पदे स्तः। सकः एषकः एते पदे भाषायां तु स्तः, यद्यपि तयोः प्रयोगः सामान्यतया न दृश्यते, ते पदे वर्तेते एव। भिन्नप्रत्ययः अस्ति वा महोदय अत्र? सत्यम्। अत्र किं भवति? अत्र मध्ये विसर्गात् पूर्वम् अकः इति पदं प्रत्ययः आगतः। एषः इति चिन्तयतु। अत्र एष अक् प्रत्ययः, अनन्तरं विसर्गः आगतः। विसर्गः इति चिन्तयतु। आहत्य किम् अभवत्? एषकः। स्पष्टं? किम् अभवत्? अत्र एषः अस्ति, तत्र मध्ये अक् इति प्रत्ययः आगतः, विसर्गः यथा पूर्वं तथा एव। तर्हि पदं किम् अस्ति? एषकः। तथैव सः इत्यस्य सकः। सः सकः, एतयोः पदयोः अर्थः समानः, न तत्र कोऽपि भेदः इति अस्माभिः अवगन्तव्यम्। तर्हि अत्र विषयः कः अस्ति? यदि एषः विष्णुः इति उदाहरणमस्ति चेत् तत्र सूत्रं किं वदति? अत्र किं भवेत्? एषः विष्णुः इत्येव श्लोके यदि लिखामः चेत् दोषः अस्ति वा नास्ति? नास्ति। अन्ये वदन्तु। एतत् तदोः सुलोपो। एकनिमिषं महोदय। गुरुराज महोदय वदतु। अत्र यदि श्लोके एषः विष्णुः इति लिखामि चेत् तत्र दोषः अस्ति वा नास्ति? नास्ति। कथं नास्ति इति वदति भवान्? एषः विष्णु, तत्र एषः पुल्लिङ्गः अस्ति, विष्णुः अपि पुल्लिङ्गः अस्ति। एषः विष्णुः सम्यक् एव भवति। सत्यं। तर्हि श्लोके सन्धिः तु नित्यः अस्ति। श्लोके सन्धिः नित्यः अस्ति।
तर्हि अत्र एषः इत्यत्र यः विसर्गः अस्ति सः विसर्गः तिष्ठति वा तस्य लोपः भवति। यथा गतकक्षायाम् अहम् उदाहरणम् उक्तवान्, यः पश्यति सः पश्यति। तत्र यः पश्यति तिष्ठति सः तत्र विसर्गः सः शब्दस्य विसर्गः तत्र न भवति। किमर्थं न भवति? सः पश्यति इत्यत्र शाकल्यस्य यः पश्यति स पश्यति अस्माभिः दृष्टं खलु। चतुर्दशोऽध्यायस्य 28 इति प्रायः उक्तवन्तः वयं। सत्यं? चतुर्दशोऽध्यायस्य वा त्रयोदशोऽध्यायस्य? तथैव एष एव वाक्यं पञ्चमोऽध्यायस्य पञ्चमश्लोकः अपि पश्यन्तु एकवारम्। अस्ति वा कस्यचित् हस्ते? निर्माणमोह तथा वा? पञ्चमोऽध्यायस्य, न तु पञ्चदशोऽध्यायस्य। पञ्चमोऽध्याये वा? यत् साङ्ख्ये प्राप्यते स्थानं तत्त्वं महोदय तद्योगैरपि गम्यते एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति। तावदेव। यः पश्यति स पश्यति द्विवारम् आगच्छति भगवद्गीतायां। महोदय अत्र यः इति दत्तं विसर्गः अस्ति। यः इत्यत्र अस्ति सः पश्यति। स पश्यति यः पश्यति। हा, सकारस्य परं सकारात् परं यः विसर्गः तस्य लोपः। यः पदस्य प्रातिपदिकं एतत् वा तत् वा नास्ति अतः एव। एकनिमिषं, सर्वे चिन्तयतु, यः पश्यति स पश्यति इति भगवद्गीतायां द्विवारम् आगच्छति। उदाहरणार्थं वदामि एतत्। अत्र पश्यति इत्यस्मात् पूर्वम् आरम्भे यः अस्ति, पश्यति इत्यस्मात् पूर्वम् अनन्तरं सः अस्ति। तर्हि सः इत्यत्र यः विसर्गः, सः विसर्गः दृश्यते वा गीतायां? न दृश्यते। न दृश्यते। किमर्थं न दृश्यते? सन्धिः अभवत् अत्र। सन्धिः अभवत्। सन्धिः किमर्थम् अभवत् अत्र? श्लोके सन्धिः नित्यः, तस्मात् कारणात्। तर्हि अत्र केन सूत्रेण अत्र विसर्गस्य लोपः इति प्रश्नः। एतावत् एतानि सूत्राणि अस्माभिः पठितानि, केनचित् सूत्रेण विसर्गस्य लोपः भवति वा? लोपः शाकल्यस्य। कदा भवति लोपः शाकल्यस्य? प्रक्रिया किमस्ति अस्माकं? यत्किमपि अस्ति सः पश्यति इति चिन्तयतु। प्रथमं सोपानं किम् अस्ति अस्माकं? स इत्यस्य आरम्भिकं रूपं किं? तत्। राम इत्यस्य प्रातिपदिकं राम, तस्मात् कारणात् राम वदामः। किन्तु सः इत्यस्य प्रातिपदिकं किं? तत्। तदनन्तरं किं? सकारः। सत्यं। सस् इति चिन्तयतु। तर्हि एषः सकारः अग्रे न गच्छति। एतेन सूत्रेण तस्य लोपः भवति साक्षात्। एतत् सूत्रं किं वदति? एतत् तत् इति अस्ति चेत् सुलोपः। तेन किं भवति? यः सकारः न तिष्ठति, स एव तिष्ठति अत्र, स पश्यति इत्येव। साधारणतया इत्यस्य अवगमनं किं भवति? कुत्रापि एषः अथवा सः अस्ति चेत् सन्धिः विवक्षितः अस्ति चेत्, यदि परपदस्य प्रथमः वर्णः हल् अस्ति चेत् विसर्गस्य लोपः, तावदेव। यदि नियमरूपेण यदि वदामः चेत्, प्रायः अहं लिखितवान् वा न अस्माकं यत् अन्यत् सञ्चिका अस्ति तत्र न स्मरामि, किन्तु एषः सः अत्र किं भवति? एषः अथवा सः कुत्रापि भवतु, एष अथवा स इति चिन्तयतु। तस्मात् परं
विसर्गः चिन्तयतु। विसर्गः न भवति अत्र। किमर्थं न लिखितुं शक्नोमि न जानामि। सामान्यतया एतस्य यदि स्मरणं कुर्मः चेत् एतादृशं स्मरणं भवितुम् अर्हति। सूत्रस्य यदि स्मरणं न भवति चेत् अनन्तरं हल् वर्णः चिन्तयतु। किमपि हल् वर्णः कुत्र अत्र एतस्यां दशायां किं भवति? अस्य लोपः एतस्य इत्येव सूत्रं वदति खलु। स्पष्टं वा सूत्रस्य अर्थः? एतादृशानि उदाहरणानि भगवद्गीतायां बहूनि सन्ति अन्यत्रापि। एकम् उदाहरणम् किं वक्तवान्? यः पश्यति स पश्यति। अत्र सकारात् परं यः विसर्गः तस्य लोपः। स्पष्टं वा? सन्धिकार्यं किमिति? गुरुराज महोदय। आम् महोदय, तत्कारणात् एष विष्णु भवति। हाँ, तस्मात् कारणात् अत्रापि किं भवति? एषः विष्णुः यदि इति एते पदे श्लोके स्तः चेत् अत्र दोषः भवति एष विष्णुः इत्येव भवेत्। तत्र न कोऽपि सन्देहः। अत्र विकल्पः अपि नास्ति। अस्मिन् सूत्रे यदि भवन्तः पश्यन्तु अत्र विकल्पः अस्ति वा? अत्र नास्ति विकल्पः। सुलोपः भवति एव। तर्हि यदि एषः विष्णु इत्यस्य स्थाने एषकः अस्ति चेत् किम् इति प्रश्नः। एषकः विष्णुः इति अस्ति चेत् श्लोके पदद्वयम् अस्मिन् प्रसङ्गे विसर्गस्य लोपः भवति वा न भवति? तर्हि अत्र श्लोके किम् उक्तमस्ति? न भवति इति। एतद् अपवादमस्ति तस्य। अकोः कथं वा दत्तमस्ति इत्युक्ते अत्र अष्टाध्याय्यां दर्शयामि, क्षम्यताम्। अत्र पश्यन्तु कुत्र अस्ति? नयसमासः अकच्। एषकः इति जायते, अस्मिन् शब्दे ककारः अस्ति, तस्य शब्दस्य हल् वर्णस्य परे लोपः न भवति। हाँ, तर्हि ककारविहितस्य अन्यत्र ककारविहितस्य अकः इत्युक्ते न कः। एतेन किं सूचितमस्ति? यदि ककारः आगतः अत्र ककारः आगच्छति चेत् तस्मिन् प्रसङ्गे लोपः न भवति। तर्हि अन्यत् सूत्रमस्ति, तस्यापि पठनं यदि कुर्मः चेत् विस्तारः भवति। तस्मात् कारणात् अहम् इदानीं न वदामि। महोदय, भवान् पूर्वं पृष्टवान् किल एतत् तदोः किमर्थं पञ्चमी नास्ति इति। पञ्चमी रूपं कथं द्विवचने एतत् तदोः इति न भवेत् एव। षष्ठी भवितुं शक्यते अथवा सप्तमी भवितुं शक्यते। सप्तमी कथं? सप्तमी द्विवचनम् अथवा षष्ठी द्विवचनम्। क्षम्यताम्। अत्र पञ्चमी तु नार्हति एव। आम्, अत्र षष्ठी अथवा सप्तमी। अत्र षष्ठी एव। सत्यम्। आम् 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 तत् तावदेव। षष्ठी एव अत्र। तर्हि अत्र तस्य कः अर्थः षष्ठेः? अत्र साक्षात् षष्ठेः तस्य स्थाने इति न भवति। महोदय, अत्र सम्बन्धषष्ठी भवति वा? तथा चिन्तयितुं सुलोपस्य एतत् कस्य लोपः? तर्हि सुलोपः सुप्रत्ययस्य लोपः। एषः सुप्रत्ययः एतत् तत् शब्दयोः इत्युक्ते सम्बन्धषष्ठी भवति वा इति प्रश्नः।
परन्तु सम्बन्धषष्ठिनिमित्तम् अनन्तरमपि एकं पदं षष्ठिरूपम् आवश्यकं किल? आमामाम् अवयव अवयवी तदपि सत्यम्। अत्र षष्ठेः किं प्रयोजनम् इति प्रश्नः। अत्र किमपि दत्तं नास्ति महोदयन। एतत् तदो यावत् ककारो नैसमासे न वर्तते तयोः यः सुशब्दः कश्च तयोः सुशब्दः इति। अत्र व्याख्याने वृत्त्यां तु षष्ठी सम्बन्धषष्ठी इत्येव दृश्यते। तस्य संहितायां विषये हलिपरतः लोपः भवति। अर्थः तु स्पष्टः अस्ति, किन्तु अत्र किमर्थं षष्ठी इति प्रश्नः। अत्र सूत्रस्य अर्थः एव पश्यन्तु। न न न तथा न। यस्मिन् एतत् शब्दस्य सुप्रत्ययान्तरूपे ककारः नास्ति तादृशस्य रूपस्य सुप्रत्ययस्य लोपः। सम्बन्धषष्ठिवत् एव प्रयोगः दृश्यते अत्र। इत्युक्ते एषः सु कस्य अस्ति? एतत् तद् एतयोः सुप्रत्ययः, तस्य सुप्रत्ययस्य लोपः इति सामान्य अर्थः। तर्हि अहं दृष्ट्वा अन्यान् पृष्ट्वा वदामि इत्यस्य विषये। इदानीं मम अपि प्रश्नः अस्ति, किमर्थम् अत्र षष्ठी सम्बन्धषष्ठी अस्ति वा व्याकरणशास्त्रे यथा षष्ठी स्थाने इत्यस्य अर्थः भवति तादृशम् अस्ति वा इति मम अपि भ्रमः प्रश्नः। दृष्ट्वा पृष्ट्वा च वदामि। तर्हि अर्थः तु स्पष्टः भवति इति मन्ये। यत्र कुत्रापि एषः सः अस्ति, तस्मात् परं यत्किमपि पदं भवतु तस्य आरम्भे यदि हल् प्रत्याहारस्य वर्णः अस्ति चेत् विसर्गस्य लोपः एतेन सूत्रेण। यदि तत्र ककारः अस्ति मध्ये तर्हि लोपः न भवति। ककार मध्ये यथा एषकः इति उदाहरणं यथा अत्र दत्तमस्ति। एषकः इति यथा एषकः रुद्रः इति अन्यत् उदाहरणमस्ति। एषकः रुद्रः अस्ति चेत् विसर्गस्य लोपः न भवति, अन्यत् किमपि कार्यं भवति, तत्तु भिन्नं प्रश्नं, तत्तु भिन्नः प्रश्नः। महोदय नर् समास अनं समासे अतः सः भिन्नः प्रश्नः। अकः एतावत्पर्यन्तं वयम् आगतः। अकः इत्युक्ते किं? तदनन्तरम् अनयसमासे इत्यस्य विषयः। अनयसमासे इत्यपि भिन्नः विषयः। तत्र किं भवति? एतावद् रूपाणि प्रायः व्यवहारे न दृश्यन्ते, तस्मात् कारणात् एव प्रायः भ्रमः जातः। यथा उदाहरणार्थं सः शिवभक्तः इति चिन्तयतु। उदाहरणमस्ति शिवभक्तः इति वदति कोऽपि। यदि एते पदे श्लोके स्तः चेत् किं भवति? शकारः हल् प्रत्याहारस्य वर्णः। तर्हि किं भवेत् अत्र? यत् सूत्रम् अस्माभिः पठितमस्ति तेन किं भवति कार्यं? स शिवभक्तः इत्येव भवेत्। सकारस्य लोपः इति स्पष्टं खलु? यदि अत्र एषः शिवभक्तः नास्ति इति चिन्तयतु, सः शिवभक्तः नास्ति, कथं वदामः? अशिवभक्तः इति एकः मार्गः। सः अशिवभक्तः, नो चेत् न शिवभक्तः। अत्र आरम्भे शिवभक्तः नास्ति इत्यस्मात् कारणात् प्रायः अभवति वा शकारस्य पूर्वम्? अभक्तः वा? अभक्तः। अशिवभक्तः इति चिन्तयतु। अशिवभक्तः अस्तु इति एकः मार्गः। अन्यः मार्गः अपि अस्ति, यस्य प्रायः वयं न उदाहरणं न द्रक्ष्यामः।
असः शिवभक्तः, असः शिवभक्तः इत्युक्ते अपि एषः शिवभक्तः नास्ति। प्रसङ्गं चिन्तयतु, कस्मिंश्चित् प्रकोष्ठे 10 जनाः सन्ति। यदि कोऽपि आगत्य वदति एषः सः शिवभक्तः, द्वितीयमस्ति सः शिवभक्तः, सः शिवभक्तः, चतुर्थः शिवभक्तः नास्ति इति चिन्तयतु, पञ्चमः अपि शिवभक्तः, तर्हि अहं कथं वदामि सः शिवभक्तः, सः शिवभक्तः, सः शिवभक्तः, असः शिवभक्तः, सः शिवभक्तः। स्पष्टं वा? भिन्नं प्रयोगः बहु भिन्नः अस्ति। अस्माभिः प्रायः न दृश्यते। तर्हि उदाहरणं स्पष्टं, यदि तत्र 5 जनाः सन्ति, चतुर्थः जनः शिवभक्तः नास्ति, तर्हि अहम् अङ्गुल्या दर्शयित्वा वदामि कः शिवभक्तः इति एकैकं। तर्हि अहं वदामि सः शिवभक्तः, सः शिवभक्तः, सः शिवभक्तः, असः शिवभक्तः, सः शिवभक्तः। एतेन किं सूचितं? चतुर्थः जनः शिवभक्तः नास्ति। स्पष्टम्? आम्। अर्थः स्पष्टः वा न सर्वेषां कृते? सर्वे किमर्थं मौनेन तिष्ठति? स्पष्टं तत्र यदि एषः शिवभक्तः अस्ति चेत् एषः शिवभक्तः तिष्ठति, तत्प्रसङ्गे किं भवति महोदय? एषः न, तत्र न आगच्छति। अ कदा आगच्छति? यदि हल् अस्ति चेत् अ आगच्छति, हल् नास्ति, स्वरः अस्ति चेत् न आगच्छति। सः विषयः अस्ति नै समासस्य। नै समास यदा वयं समासस्य विषयस्य पठनं कुर्मः तदा एतत् स्पष्टं भवति। नै समासे किं भवति? यदि हल् वर्णस्य अस्ति चेत् पूर्वम् अकारः आगच्छति, यदि स्वरः अस्ति चेत् पूर्वं नकारः आगच्छति। यदि एषः अस्ति चेत् न एषः। तेन किं भवति? नैषः। नैषः भवति। स्पष्टं? नैषः अथवा असः। असः सकारः अस्ति चेत्, एषः अस्ति चेत् नैषः। अर्थः तु समानमेव, नै समासः भवति द्वयोः स्थानयोः अपि। तर्हि यथा वयं अहम् उक्तवान्, एतादृशानि उदाहरणानि सामान्यतया न दृश्यन्ते। तर्हि महर्षिपाणिनिः कुत्रचित् एकमपि उदाहरणमस्ति चेत् तस्य अष्टाध्याय्यां तेन परिगणना तु कृता एव अस्ति। तस्मात् कारणात् अत्र इत्यस्मिन् सूत्रे एतत् तदोः सुलोपः हलिसंहितायाम् इति सूत्रस्य मुख्य आशयः। यदि तत्र मध्ये ककारः अस्ति, नो चेत् अनै समासस्य अपि उपयोगः भवति चेत् विसर्गस्य लोपः न भवति। उदाहरणार्थम् अत्र असः शिवभक्तः इति श्लोके अस्ति चेत् किम् इति प्रश्नः उदेति। इदानीं किं भवेत्? श्लोके यदि पदद्वयम् अस्ति एतादृशं, तर्हि किं कुर्मः? भवद्भिः यत् ज्ञातम् इदानीमेव तं चिन्तयित्वा वदतु, तद् ज्ञानं चिन्तयित्वा वदतु। अत्र किं भवति? शिवभक्तः एतत् तदोः सुलोपो अकोरणै समासे हलि। तेन किं? तेन विसर्गस्य लोपः भवति वा न भवति? अकः अत्र अनै समासः, नै समासः अस्ति चेत् अनै समासः, अतः अनै समासः अत्र न भवेत्, न भवति, विसर्गस्य लोपः न भवति। तर्हि तस्य सूत्रस्य प्रसक्तिः नास्ति। अत्र तस्य सूत्रस्य अत्र प्रसक्तिः एव नास्ति। किमर्थम्? अत्र नै समासः अस्ति। नै समासः अत्र अस्ति, तस्मात् कारणात् तस्य सूत्रस्य प्रसक्तिः न भवति। सूत्रे किम् उक्तमस्ति? अनै समासे एतत् तदोः सुलोपः।
अत्र तु नै समासः, तर्हि एतस्य सूत्रस्य कार्यं न भवति। अनै तर्हि किं समासे भवेत्? अपि नै समासः महोदय। किं अनै समासे इति पदमपि नै नै समासः समासे वा? सत्यं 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 नै समासः इति समासः अस्ति। यदि एतादृशसमासः न भवति चेत् किम्? अनै समासः। अनै समासे इत्युक्ते किं? नै समासः नास्ति। नै समासः यत्र नास्ति तस्मिन् प्रसङ्गे एतत् तदोः सुलोपः हलिसंहितायां। किन्तु एतस्मिन् उदाहरणे नै समासः अस्ति, तस्मात् कारणात् विसर्गस्य लोपः न भवति। तर्हि किं? यथा पूर्वं यत् कार्यमस्ति तत्तु करणीयम् एव। यथा अस्ति अत्र, अनन्तरं सकारः अस्ति, शिवभक्तः अस्ति अत्र, तस्य किं भवेत्? ससजुषोः रुः, तेन किं? रेफः, खरवसानयोर्विसर्जनीयः। अत्र खर् अस्ति वा? अस्ति खलु चकारः, तेन किं? विसर्गः। अनन्तरं किं? विसर्जनीयस्य सः। अनन्तरं वाशरी, वाशरी किं वदति? विसर्गः भवेत्, नो चेत् सकारः भवेत्। अनन्तरं किं? स्तोः तेन किं भवेत्? शकारः। तर्हि आहत्य किं भवति? असशिवभक्तः। स्पष्टं? क्लेशकर उदाहरणं। तर्हि सामान्यतया एतस्य उपयोगं न भवति इति अस्माकं सौकर्याय एव। तर्हि उदाहरणं स्पष्टं वा? आं महोदय। महोदय नै समास इत्युक्ते पुनः एकवारं समास न समासस्य विषयस्य अध्ययनं वयं न कृतवन्तः, किन्तु नै समास सामान्य अर्थः किम् अस्ति? नै समासः विरुद्धार्थं सूचयति। उदाहरणार्थं तावदेव चिन्तयतु, शिवभक्तः अस्ति, कोऽपि शिवभक्तः अस्ति, शिवभक्तः नास्ति इति वदामः। कथं वदामः? अशिवभक्तः, तावदेव। अशिवभक्तः इत्युक्ते शिवभक्तः नास्ति, तावदेव। शुद्धम् अशुद्धम्? उत्तमं, शुद्धं। शुद्धम् इति पदमस्ति, किं सूचयति? शुद्धिः सूचयति। अशुद्धं किं सूचयति? शुद्धिः नास्ति। तर्हि अत्र किम् अभवत्? नै समासः अभवत्। इति पदं तु समस्तपदं खलु, अत्र सन्धिः करणीया वा? न कर्तुं शक्नुमः। अशुद्धम् इति एकमेव पदं, समस्तपदं। तत्र एतस्य समस्तपदस्य उत्पत्तिः कथम् अभवत्? पूर्वं शुद्धमेव पदमासीत्, तस्मात् पूर्वम् अकारस्य योजना अभवत्। कथम्? अत्र नै समासः, शुद्धम् इत्यस्य विरुद्धार्थं सूचनाय, यतो हि अत्र शकारः हल् प्रत्याहारस्य वर्णः, तस्मात् कारणात् नै समासनिमित्तम् अकारः आगतः, तेन अशुद्धम् इति अभवत्। तथैव यदि पदमस्ति, तत्र आरम्भे हल् वर्णः अस्ति इति चिन्तयतु। यथा उदाहरणार्थं चिन्तयतु कोऽपि, आस्तिकः। आस्तिकः, आस्तिकः इत्युक्ते किम्? आस्तिकः इति जानाति वा? वेदे श्रद्धा अस्ति चेत् आस्तिकः। वेदेषु श्रद्धा बुद्धिः अस्ति चेत् सः आस्तिकः इति मूल अर्थः। इदानीं तु जनाः ईश्वरे श्रद्धा अस्ति चेत् आस्तिकः इति चिन्तयति, किन्तु अस्माकं शास्त्रानुगुणं वेदेषु श्रद्धा अस्ति चेत्, वेदेषु यद् उक्तमस्ति तत् सत्यम् इति मम मनसि श्रद्धा अस्ति चेत् अहम् आस्तिकः इति अर्थः। यदि कोऽपि वेदेषु श्रद्धाभावं न धारयति चेत् सः कः? न आस्तिकः। इत्युक्ते किं? नास्तिकः। स्पष्टं? तर्हि अत्र नकारः कुतः आगतः? नै समासनिमित्तं। किमर्थं नकारः न अकारः? अत्र आरम्भे स्वरः अस्ति, तस्मात् कारणात् इति नै समासस्य विषयः। स्पष्टं वा? समासस्य बहवः प्रकाराः सन्ति, तेषु नै समासः इति एकः समासः।
अत्र नै समासे इत्युक्ते अनै समासे इत्युक्ते नै समास नास्ति विरुद्धार्थकम् सत्यं यदि नै समास अत्र नै समासः अस्ति वा सः पश्यति नास्ति नास्ति तस्मात् कारणात् विसर्गस्य लोपः ओ अत्र नै समासः अस्ति वा अस्ति अस्ति असः इति रूपम् अस्ति खलु नै समासः अस्ति नै समासः अत्र अस्ति तस्मात् कारणात् विसर्गस्य लोपः भवितुं नार्हति इत्येव विषयः अपवादः नै समासः अस्ति चेत् विसर्गस्य लोपः न भवति इत्येव स्मरन्तु एतत् असः शिवभक्तः तदनन्तरं किं कुर्मः अन्तिमं रूपम् इदानीमेव दृष्टं खलु असः शिवभक्तः अस्य शिवभक्तः इदं रूपं जातं खलु तस्य पर्यायरूपमपि अस्ति असः शिवभक्तः इति तदपि भवति असः शिवभक्तः वाशरि इति तत्र विकल्पः अस्ति असः शिवभक्तः एते रूपे भवति भवतः किमर्थं विसर्गस्य लोपः न भवति या प्रक्रिया अस्माभिः पूर्वमेव पठिता तया प्रक्रिया एते विकल्पे स्तः स्पष्टं तर्हि आहत्य कः अर्थः यत्र कुत्रापि एषः अर्थं जानन्तु एषः नो चेत् सः इति अस्ति तस्मात् परं यत् किमपि पदमस्तु तस्य आरम्भे हल् वर्णः अस्ति चेत् किं भवति लोपः विसर्गस्य लोपः स्पष्टं यदि एषकः अथवा सकः अस्ति चेत् किं भवति लोपः न भवति थैंक यू तर्हि अत्र किं भवति विसर्गस्य लोपः न भवति विसर्गस्य लोपः न भवति इत्येव स्मरन्तु सामान्यस्मरणं लोपः न भवति अनन्तरं यदि नैषः अथवा असः इति भवति चेदपि किं विसर्गस्य लोपः न भवति तर्हि महोदय किमर्थं विसर्गः इति भवान् वदति सु इति एव पदं किल सत्यं सत्यं बहु उत्तमं सुलोपः एव वक्तव्यं बहु उत्तमं महोदय सुलोपः न भवति कदा न भवति ककारः यदि अस्ति नो चेत् नै समासः अस्ति चेत् सुलोपः न भवति यदि एतादृशी स्थितिः नास्ति तर्हि सर्वत्र एषः सः तस्मात् परं यदि किमपि पदमस्ति तस्य प्रथमः वर्णः हल् प्रत्याहारस्य वर्णः अस्ति चेत् तत्र एतत् तदोः सुलोपः भवति तस्मात् कारणात् किं भवति एष एव तिष्ठति नो चेत् स एव तिष्ठति यथा अस्माभिः अत्र दृष्टमस्ति सः पश्यति स पश्यति भवति अत्र भिन्ना परिस्थितिः अत्र का परिस्थितिः अत्र एतद् अस्ति वा तद् अस्ति वा नास्ति तस्मात् कारणात् इत्यस्य प्रसक्तिः नास्ति अन्यः नियमः भवति अत्र स्पष्टं सूत्रस्य अर्थः स्पष्टम् एतेन अपवादं सूचितमस्ति एतत् मुख्यप्रक्रिया एतत् स्पष्टम् अभवत् किन्तु अस्माकं समयः अपि जातः तर्हि अत्रैव स्थगयामः खलु अस्तु तर्हि अग्रिमायां कक्षायाम् एतयोः सूत्रयोः पठनं कृत्वा समाप्तिः कुर्मः तर्हि अन्तिमां प्रार्थनां करोतु कृपया कोऽपि ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते
पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। Hari धन्यवाद। Om Sarvesham. So I धन्यवाद। think some of let me stop the recording.